अथ एकषष्टितमः सर्गः। विश्वामित्रो महात्माथ प्रस्थितान् प्रेक्ष्यतान् ऋषीन् अब्रवीन् नरशार्दूलः सर्वांस्तान् वनवासिनः। महान् विघ्नः प्रवृत्तोऽयम् दक्षिणामास्थितो दिशम् दिशमन्यां प्रपत्स्यामः तत्र तप्स्यामहे तपः। पश्चिमायां विशालायां पुष्करेषु महात्मनः सुखं तपश्चरिष्यामः परं तद्धि तपोवनम्। महातेजाः पुष्करेषु महामुनिः तप उग्रं दुराधर्षम् तेपे मूलफलाशनः। एतस्मिन्नेव काले तु अयोध्याधिपतिर्नृपः अम्बरीष इति ख्यातो यष्टुं समुपचक्रमे। वै यजमानस्य चुमिन्द्रो जहारः प्रणष्टे तु पशौ विप्रो राजानमिदमब्रवीत्। पशुरद्य हृतो राजन् प्रणष्टस्तव दुर्नयात् अरक्षितारं राजानं घ्नन्ति दोषा नरेश्वर। प्रायश्चित्तं महद्येतत् नरं वा पुरुषर्षभ आनयस्व पशुं शीघ्रं यावत् कर्म प्रवर्तते।
उपाध्याय वच श्रुत्वा सराजा पुरुषर्षभा अन्वियेश महाबुद्धिः पशुं गोभिः सहस्रशः देशान् जनपदान् स्थान्स्तान् नगराणि वनानि च आश्रमाणि च पुण्यानि मार्गमाणो महीपतिः सपुत्र सहितं तात सभार्यं रघुनंदना भृगुतुंदे समासीनं रुचिकं संददर्शः तमुवाच महातेजः प्रणम्याभिप्रसाद्य च ब्रह्मर्षिं तपसा दीप्तं राजर्षिरमितप्रभः पृष्ट्वा सर्वत्र कुशलम् रुचिकं तमिदं वचः गवां शतसहस्रेण विक्रीणीषे सुतं यदि पशोरर्थे महाभागा कृतकृत्योऽस्मि भार्गव सर्वे परिसृता देशाः याज्ञियं न लभे पशुं दातुमर्हसि मूल्येन सुतमिकमितो मम एवमुक्तो महातेजः रुचिकस्त्वब्रवीद्वचः नाहं ज्येष्ठं नरश्रेष्ठ विक्रीणीयां कथंचन रुचिकस्य वच श्रुत्वा तेषां माता महात्मनाम् उवाच नरशार्दूलम् अम्बरीशं तपस्विनी अविक्रेयं सुतं ज्येष्ठम् भगवानाह भार्गवः ममा
दयितं विद्धि कनिष्ठं शुनकं नृपा तस्मात् कनीयसं पुत्रं न दास्ये तव पार्थिव प्रायेण हि नरः श्रेष्ठ ज्येष्ठाः पितृषु वल्लभाः मातॄणां तु कनीयां सह तस्माद्रक्षे कनीयसम् उक्तवाक्ये मुनौ तस्मिन् मुनिपत्न्यां तथैव च शुनश्चेभ स्वयं राम मध्यमो वाक्यमब्रवीत् पिता ज्येष्ठमविक्रेयम् माता चाह कनीयसम् विक्रीतं मध्यमं मन्ये राजन् पुत्रं नयस्व माम् गवां शतसहस्रेण शुनश्चेभं नरेश्वरः गृहीत्वा परप्रीतो जगाम रघुनन्दन अम्बरीशस्तु राजर्षिः रथमारोप्य सत्वरः शुनश्चेभं महातेजाः जगामाशु महायशाः इत्यार्षे श्रीमद् रामायणे वाल्मीकीय आदिकाव्ये बालकाण्डे एकषष्टितमः सर्गः